तथा लघुकाय अस्ति दिवस चतुर्विंशति घंटा
प्रति बार सूर्योदय सूर्यास्त मन स दर्शन शक्नोति एवं लघुकाय प्रदेश उपविशति स्म परन्तु स वदति अनन्तरं स बालः राजकुमारः पृच्छति भवान् किमर्थं मधुना वदतु अस्तमनं गच्छतु सूर्य नाहं तथा न करिष्यामि किमर्थं न स स्वयं भविष्यति अहं किमर्थं करिष्यामि अतः स जानाति स्वशक्तिं स जानाति परन्तु तथापि अहङ्कारं प्रति यदि अहमेव वदामि चेत् सूर्य अपि अस्तमनं गन्तुं शक्नोति इति एवं बहु सुन्दरतया अस्य अनुवादः वर्तते तथया षोडशाध्याये आत्मनां शरीरस्य च भिन्नता वर्तते वसुदेव कुटुम्बकम् इति भावना तत्र प्रतिपादिता वर्तते अत्र अन्यत् एकं यदा श्रान्तवान् भवति कथा नायकः भवति कन्या राजकुमारः सः चित्राङ्कने अत्यन्त रुचिशीलः वर्तते सः वदति एक बालकेन एकवारं तु ज्येष्ठानाम् उपेक्षया सः चित्राङ्कनं त्यजति किमर्थं सः वदति अहं तत् चित्रं करोमि ज्येष्ठाः अवगन्तुं न पारयन्ति ज्येष्ठानां किमपि ते किमपि न जानन्ति तेषां बुद्धिः एव नास्ति ते अस्माकं भावान् अवगन्तुं न शक्नुवन्ति इति वदति स एवं अहं दौर्भाग्यात् चित्रं योजयितुं न शक्तवान् तदुत्तमं चित्रम् आसीत् एकं स एकं किञ्चित् माने भिन्नप्रकारकम् एव चित्रं योजयति सः वदति कि चित्रद्वयं करोतु एकः अजगरः अजगरस्य चित्रम् अङ्कनीयं यः एकं गजस्य भक्षणं कृत्वा सिद्धः अजगरस्य अजगरः अन्य यदा क्षिधान्तः आसीत् अजगरः अनयोः अजगरयोः चित्रम् अङ्कयतु इति एकस्य कृते वदति अस्य वस्तुतः किं भवति स्थितिः अजगरः यदा गजस्य भक्षणं करोति तदापि तस्य बहु किमपि परिवर्तनं न भवति परन्तु सः तथा एव चित्रम् अङ्कयति तस्य अजगरस्य अन्तः तथा किं वर्तुलाकारं करोति किञ्चित् उच्चावचनं करोति यथा तस्य मध्ये उदरे कश्चन गजः शयनं करोति तथा चित्रं सः अङ्कयति इत्युक्ते बालानाम् आकाङ्क्षा तथा भवति यत् वयं तत् पूरयितुं न शक्नुमः तदा ते मध्ये एते किमपि न अवगच्छन्ति चित्राङ्कनकला न जानन्ति वृद्धाः अतः उपेक्षाभावेन चित्रं त्यक्तवान् अनन्तरम् एकम् उत्तमं माध्यमं यदा सः प्राप्नोति सः वदति मम कृते एकम् एतादृशं चित्रं करोतु यत्र मम मेषः शयनं कर्तुं शक्नुवन्ति क्रीडनं कर्तुं शक्नुवन्ति अनन्तरं तत्र धावनं कूर्दनं कर्तुं शक्नुवन्ति यः चित्रकारः सः तु समस्यायां पतितः किमिदं चित्रम् अङ्कनीयम् अन्ततः गत्वा सः गर्गति एकं चतुर्वर्गाकारं चित्रम् अङ्कितवान् एक उक्तवान् सः एषा एका पेटिका वर्तते पेटिकां नयतु अत्र भवतः मेषान् स्थापयतु अत्र ते कूर्दनं कुर्वन्तु वा ते नर्तनं कुर्वन्तु किमपि कुर्वन्तु वस्तुतः अत्र चित्रे किमपि नास्ति केवलम् एकं चतुर्वर्गाकारं चित्रं परं तेन बालस्य मनसि महान् सन्तोषः यतोहि अस्य अस्याः पेटिकायाः अन्तः मम मेषाः सहितुं शक्नुवन्ति कुर्दनं कर्तुं शक्नुवन्ति नर्तनं कर्तुं शक्नुवन्ति इति अतः एतादृशः बालानां भावः एव यदि कुत्रचित् वर्णिताः भवन्ति तर्हि कदाचित् तद् बालसाहित्यम् इति वक्तुं वयं शक्नुमः अत्र बहु किमपि वक्तव्यमस्ति अग्रे वक्तव्यमस्ति अतः अपि सन्तवर्णचित्रपतनस्य विषये प्रातः धनुसुपाध्यायमहोदयायाः पत्रम् आसीदेव अत्र वस्तुतः वने भवन्तः चत्वारः बालाः जलाशयकुले हस्तिनं विलोक्य उभयभीताः भवन्ति अनन्तरं मैत्रीं सम्पाद्य मित्रस्य श्वेतहस्तिनं पृष्ठे उपविश्य स्वप्नकल्पितं स्नानं दत्त्वा सुखकीटेन मिलन्ति हठात् एका कुपीडिका श्वेतहस्तिना सुन्दरमध्ये भविष्यति निस्सहाय श्वेतहस्ति यदा शिक्षितुम् इच्छति तदा सः सुपकीटः किं भवति चित्रपतङ्गरूपेण निर्गच्छति सुन्दर तेन सा पिपीलिका बहिरागच्छति किम् आश्चर्यं सा पिपीलिका बहिरागत्य एकः सप्तवर्णचित्रपतङ्गः अभवत् ततः सः वदति अहं पृथिव्यां किं किम् अपि द्रष्टुम् इच्छामि ते बालाः वदन्ति वयं हस्तिनः पृष्ठे आरोप्य वयं सर्वमपि विश्वं भावयितुं शक्नुमः परं सम्प्रति अहं लघुकाय अस्मि पुनः मम शरीरम् अत्यन्तं कोमलमस्ति कथम् अहं भ्रमणं करोमि तदा बालाः चिन्तयन्ति ते
येषां कल्पना प्रस्तुतम् एकं तथ्यम् आगच्छति अते पुष्पाणाम् उपरि पुष्पं तदुपरि पुष्पं संस्थाप्य एकं सुन्दरं पुष्पभवनम् एव रचयन्ति तदुपरि वदन्ति कि भवान् चित्रपतङ्ग उपविशतु स्वयं विश्वस्य भ्रमणे नयामि तत्र एव तथा ग्रन्थसमाप्तः अस्ति अनुवादः बहु उत्तमः अस्ति केवलम् अत्र पञ्चदशवाक्यानि वा दशवाक्यानि सन्ति चित्राणि सन्ति अनन्तरं संस्कृतानुवादः वर्तते मूल आङ्ग्लभाषाया अपि अन्तिमे दत्तः वर्तते वस्तुतः अस्माकम् अनर्स् कोर्स् मध्ये एतत् प्रथमपाठ्यपुस्तकम् अस्ति प्रथमवर्षे छात्राणि कृते वस्तुतः पश्चिमवङ्गे बि ए फस्ट् इयर् मध्ये छात्राः आगच्छन्ति ते कदाचित् अनधीतसंस्कृतछात्राः इति वक्तुं शक्यते यतोहि ते सप्तम अष्टमवर्गयोः पञ्चाशत् अङ्कान् कदा पठितवन्तः विश्रुतवन्तः अपि उच्चमाध्यमिकस्तरे यदि पठन्ति चेत् उत्तमं तत् पठन्ति अपि तद् कदाचित् अस्माकं मनस् कोर्स्तः अपि कठिनं भवति नो चेत् दोषयुक्तं भवति अतः वयम् अस्माकं महाविद्यालये एवं कश्चन पाठ्यक्रमः निर्मितः अस्ति तत्र वर्णमालातः ते पठन्ति व्याकरणं पठन्ति साहित्यम् आधुनिकसाहित्यं यावत् पठन्ति तत् एतत् पुस्तकं पठित्वा तेषाम् एवम् आग्रहः जातः इत्युक्ते अहं दशदिनानाम् अनन्तरं तत् पुस्तकं मम हस्ते प्राप्तवान् अतः पाठ्यक्रमे अपि एवमेव पुस्तकान् स्थापनीयाः अनन्तरं चलदूरवाणी किं चमत्कारिकचलदूरभाषा इति ऋषिराजस्य पुस्तकमपि वर्तते तत् पुस्तकमपि साकं बालाः पठन्ति अतः पाठ्यक्रमे तथैव पुस्तकानि भवेयुः इति मम मतिः गीता महापौत्रयोः लघुकथासङ्ग्रहः वर्तते बहु उत्तमकथासङ्ग्रहः असमीयभाषया लिखितः परन्तु अत्र एतत् पुस्तकं किमर्थं मया स्वीकृतम् इत्युक्ते एतत् मूलतः साधुकथासङ्ग्रहः इति आसीत् असमीयभाषया बालानां कृते कथाः याः उच्यन्ते साधुकथा इति उच्यन्ते वदन्ति ताः परन्तु अनुवादात् परं तत् बालकथापुस्तकं नास्ति तत् अनुवाद एवं दोषयुक्त अस्ति पुनः एवं कठिन अनुवादः अस्ति तत् बालसाहित्यम् इति इत्युक्ते यत् अत्युत्कृष्टं बालसाहित्यम् आसीत् असमीयभाषया भाषायाः तत् संस्कृते अनुवादात् परं प्रौढसाहित्यम् अपि नास्ति तत् बालसाहित्यं तु नास्ति तदेव अनन्तरं बालानां विवेकानन्दः इति चतुर्णां पुस्तकानाम् उत्तमसन्तः अस्ति चित्राणि उत्तमानि सन्ति परन्तु अनुवादः तथा उत्तमः नास्ति यत् बालानां मनम् आकर्षयति स्वामी विवेकानन्दस्य जीवने सरसघटना इति पुस्तकम् अपि उत्तमग्रन्थः अस्ति अनुवादः अपि उत्तमः अस्ति परन्तु वयं यत् इच्छामः बालकत्वं तत् पुस्तके नास्ति कुत्रापि इतोपि सरलभाषया यदि एतत् पुस्तकं लिखितम् अभविष्यत् कदाचित् एतत् बहु उत्तमम् अभविष्यत् आं सुभाषवेदालङ्कारमहोदयेन बहूनि गीतानि रचितानि सन्ति तानि गीतानि क्वचित् अनुवादरूपाणि सन्ति क्वचित् मूलतः एव ते संस्कृतभाषया लिखितानि सन्ति यथा एकं त्वमेव माता पिता त्वमेव इति ज्ञानेन त्वं पादकोशि जगतां चराणां त्वं रक्षकोऽसि जगतां चराणां त्वं विस्तृतोऽसि जनको ग्रहाणां संसारसंहारकस्त्वमेव अत्र छन्दः समानं नास्ति परन्तु प्रायशः तेन स्वरेण एव लिखितमस्ति एवालि तेरे वन्देहम् इति स्वरेण लिखितं गीतम् ईश भक्तस्तु धिया वयं श्याम सत्कर्मयुक्ता वयं सत्पथा सर्वदायि गतले मम सर्व एव सत्पुत्रा वयं मम कण्ठः तथा उत्तमः नास्ति अतः कदाचित् गीतस्य अपमानं भवेत् मम गानेन तथैव ये मे वदन्ति लोकोक्ति स्वरेण हे राष्ट्रभक्तायाहि गुरुशास्त्रं च निजवेदं जैनिज दत्तं बलिदानं कुरुत्वं तेषां संस्मरणम् एवं तेषां गीतपुस्तकानि कदाचित् पञ्चगीतपुस्तकानि सन्ति एवं गीतानि सन्ति तत्र आवच्य तुमि लिखाय झाकि हिन्दुस्तानकि इति गीतस्य तु
निस्सहाय श्वेतः अस्ति चिक्कितुं तारवत् आचिम् इति उच्यते अक्षिकः श्वेतः अस्ति तेन सा पिपीलिका बहिरागच्छत् किन्तु आश्चर्यं सा पिपीलिका बहिरागत एक सप्तपर्णं सूत्रपदं भवति तथैव कोमलभावनाः अपि रक्षणीया भवन्ति तथा उक्तवान् कथं पुष्पाणाम् उपरि ते चित्रपतङ्गं स्थापयित्वा नयन्ति ध्यानप्रयोगः अपि घातकः दोषः वर्तते बालसाहित्ये यथा बालानां विवेकानन्दः इति ग्रन्थे तथैव दोषाः सन्ति यत्तु बालाः एकवारं पुस्तके पठितुमिति तेषां दोषाणाम् अभ्यासं करिष्यन्ति चेत् गतं सर्वमपि उपक्रमणिका संवादशैली अपि बालसाहित्ये किञ्चित् रोचकं भवेत् यथा पितामह पौत्रयोकथा भवति तत्र प्रतिकथा प्रतिकथं प्रारम्भे पितामह पृच्छति किं भवान् उत्तमं कार्यं किमपि कृतवान् वा तर्हि अहम् एकां कथां वदामि एवं यथा पितामह पौत्रः त्वम् अद्य अद्य अहं कथं न श्रावयामि पौत्र किमर्थं किमर्थं पितामह तम अद्य तं नारिकेलं लड्डुकं प्राप्य स्वयमेव शीघ्रं मुखे प्रक्षिपति भगिन्यः याचिका अपि ते न दत्तवन्तः किमिदम् उचितं वर्तते स्वार्थबुद्धिभावः अत्यन्तं गरः यदि स्वल्पमपि वस्तु प्राप्यते तर्हि कन्यश्री भगिनी तस्यांश विशेषं प्रदाय भक्ति एवमपि तत्र योजितं भवति यथा वयं शक्तिमान् सीरियल् मध्ये अन्ते वयं पश्यामस्म अधुना उपदेशाः अपि योजिताः सन्ति ते बालानां कृते निर्दिशति भवन्तः एवं कर्तुं कुर्वन्तु एतदेतत् करणीयम् इति उपसंहाररूपेण एतत् वक्तुं शक्यते संस्कृते बालसाहित्यनिर्माणार्थम् इतोपि बहु किमपि करणीयं वर्तते केवलं बालोपयोगिचित्रयोजनेन बालसाहित्ये प्रकृष्टता नायाति केवलं चित्रयोजनेन अहम् एकस्य उदाहरणं दातुं शक्नोमि केशवदवे महोदयस्य एकम् उत्तमकथाग्रन्थ एव अस्ति कथा कुटुम्बम् इति बहु सुन्दरग्रन्थः अस्ति चित्राणि सुन्दराणि सन्ति परन्तु तत्र दोषाः एवं सन्ति ये तत् आमूलचूर्णं कोऽपि पठितुं न शक्नोति धैर्ये तर्हि तत् बालसाहित्ये कथमपि तत् न भवेत् दोषाः न भवेयुः तथैव यत्र प्रयोगः बालपदोपि भवेत् विषयानुसारम् उपस्थापनं बालानां भावानुगुणं वयोनुगुणं बोधानुगुणं च भवेत् यदि स्वामिनां स्वामी विवेकानन्दस्य अन्येषां युगपुरुषाणां वा बाल्यकालघटनाः बाल्यलीलां वा सचित्रं सरसतया सरलतया भाषया बालकथरूपेण समुपस्थाप्यते चेत् तद् बालानां कृते सर्वताकर्षकं मनोरञ्जनं भविष्यति उपदेशाः सन्देशाः च विशिष्य बालानां कृते प्रेरणाप्रदाः सन्ति तेषां संस्कृतरूपान्तरमपि बालसाहित्यान्तर्गतं कर्तुं शक्यते धन्यवादः।